राधे राधे। अद्य अहं विना तैलेन मैगी एतस्य निर्माणं करोमि। बहु स्वादिष्टं भवति। आगच्छन्तु, मया सह सर्वे पश्यन्तु। सर्वप्रथमं पलाण्डुः, धान्यकपत्रं, जम्बीरफलं, मरीचिका, रक्तफलं, जलं, मैगी सर्वं नीत्वा पात्रं स्थापयामि चुल्याः उपरि। तन्मध्ये किञ्चित् जलं ददामि। जलं यदा उष्णं भवति तदा सर्वाणि व्यञ्जनानि तन्मध्ये अहं स्थापयामि। स्थापयित्वा मिश्रणं कृत्वा तन्मध्ये किं कर्तव्यम् इदानीं? कृष्णमरीचिका, अखण्डकृष्णमरीचिका ददामि, जीरकं ददामि। दत्वा पुनः मिश्रणं करोमि। सर्वे एकवारं गृहे कुर्वन्तु, बहु स्वादिष्टं भवति। अधुना लवणं दत्वा पुनः मिश्रणं कर्तव्यं। विना तैलेन भवति, परन्तु बहु स्वादिष्टं भवति। अधुना किं कर्तव्यं? सम्यक् रूपेण मिश्रणं कृत्वा एतस्य मध्ये पुनः जलं दातव्यम्। अहम् एकचषकपरिमितं जलं दत्तवती। दत्वा मैगी स्थापयामि। इदानीं मिश्रणं कर्तव्यं। मैगी यदा सम्यक् रूपेण मिश्रणं भवति, सिक्तं भवति, कथनं जातं, तदा किं कर्तव्यं? तन्मध्ये स्वादिष्टचूर्णमस्ति, तत् स्वादिष्टं चूर्णं दातव्यं। दत्वा जम्बीरफलस्य रसं तन्मध्ये दातव्यं। बहु स्वादिष्टं भवति। उपकाराय न भवति, कारणं मैगी सर्वे वदन्ति न तु उपकाराय, परन्तु अहं सम्यक् रूपेण कर्तुम् इच्छामि। तर्हि इदानीं जातं, सर्वे आनन्देन खादन्तु, अहमपि खादामि। नमो नमः।